श्रीमद्देवी भागवत महापुराणम् अथ प्रथम खण्डः ॐ श्रीमद्देवी भागवत महात्म्यम् पञ्चमोऽध्यायः श्रीमद्देवी भागवत पुराण की श्रवण विधि श्रवणकर्ता के लिए पालनीय नियम श्रवण के फल तथा महात्म्य का वर्णन ओम श्री ऋषय उचुः सूत सूत महाभाग श्रुतम महात्म्यमुत्तमम् अधुना श्रोतुमिच्छामः पुराण श्रवणे विधिम् श्री सूत उवाच श्रूयतां मुनया सर्वे पुराण श्रवणे विधिं नराणां श्रृण्वतां येन सिद्धे स्यात् सार्वकामिकी आदौ देवाज्ञमाहूय मुहूर्तं कल्पयेत् सुधे आरभ्य शुचिमासं तु मासषटकं शुभावहं हस्ताभिमूलपुष्येक्षे ब्रह्ममेत्रेन्दुवैष्णवे सत्तिथो सुगवारे च पुराणश्रवणं शुभम् गुरुभादवेदवेदाब्ज सराङ्गाब्धिगुणैक्रमात् धर्माप्तेरिन्दिरा प्राप्तिः कथा सिद्धे परं सुखम् पीडात् गोपते भयम् ज्ञानप्राप्ते क्रमात् फलम् पुराणश्रवणे चक्रम् शोधये शिवभासितम् अथवा प्रीतये देव्या नवरात्रचतुष्टये शृणुयागन्यमासीपे इति वा रक्षशोधिते संहारं तादृशं कार्यं विवाहादोचयादृशं न वा यज्ञे चाप्यस्मिन् विधेयं यत्नतो बुधे सहाया बहवा कार्या दम्भलोभविवर्जिता चतुराष्टवदान्याश्च देवी भक्तिपरा नराः देशा यत्नेन वातेयम् देशे देशे जने जने आगन्तव्यमिहावश्यम् कथा देव्या भविष्यति सौराश्च गणपत्याश्च सेवा सात्तश्च वैष्णवाः सर्वेषामपि सेव्येयम् यतो देवा सशक्तयः श्रीमद्देवी भागवत पेयो सरसनूनुपे आगन्तव्यम् विशेषेण कथार्थम् प्रेम तत्परे ब्राह्मणाद्याश्च ये वर्णाः स्त्रिया चाश्रमणिस्तथा सकामाश्चापि निष्कामाः पातव्यम् ते कथामृतम् नावकाशा कदाचित् स्यान् न वाः श्रवणे पितेः आगन्तव्यम् यथा कालम् यज्ञे पुण्याक्षणस्तिथि विनयेनेव कर्तव्यम् एवमाकारणम् नृणाम् आगतानम् च कर्तव्यम् वासस्थानम् यथोचितम् कथास्थानम् प्रकर्तव्यम् भूमौ मार्जनपूर्वकम् लेपनम् गोमयेनाथ विशालायाम् मनोरमम् कार्यस्तु मण्डपो रम्यो रम्भातम्बूपशोभितः वितानमुपरिष्ठातु पातकाध्वजराजितः वक्तुश्चेवासनम् दिव्यम् सुखातरणसंयुतम् रचितव्यम् प्रयत्नेन प्राङ्मुखम् वा पृदङ्मुखम् यथोचितानि कुर्वीत श्रोतॄणामासनानि च नृणाम् चैवाथ नारीणाम् कथा श्रवणहेतवे वाग्मीदान्तस्तशास्त्रज्ञो देव्याराधन तत्परः दयालु निःस्पृहो दक्षो धीरो वक्तोत्तमो मतः ब्रह्मण्यो देवता भक्तः कथारसपरायणः उदारो लोलुपो नम्रः श्रोता हिंसादिवर्जितः पाखण्डनिरतो लुब्धः ेण धर्मध्वजस्तथा निष्ठुरा क्रोधनो वक्ता देवी यज्ञेन शस्यते संशयच्छेदनायेकः पण्डितश्च तथा गुणः श्रोतृबोधकृत्यागः
कायो वक्तु सहायकृत मुहूर्ता दिवसा द्वाग वक्त्रे श्रोता दिविजने कर्तव्यं चोर कर्मादि ततो नियम कल्पनम् अरुणोदय वेलायां स्नाया सोचं विधाय च संध्या तर्पण कार्यं च नित्यं संक्षेपतश्चरे कथा श्रवण योगस्त्व सिद्धये काश्चदापये समस्त विघ्नहर्तारं आदो गणपतिं यजेत् कलशांश्चापि संस्थाप्य पूजयेत् तत्र दिग्भवान् वटुकं क्षेत्रपालं च योगिनी मातृका तथा तुलसीं चापि सम्पूज्य ग्रहान् विष्णुं च शङ्करं तवाक्षरेण मनुना पूजये जगदम्बिकां सर्वोपचारे सम्पूज्य श्रीभागवत पुस्तकं श्रीदेव्या मामयी मूर्तिं यथावच्छोभनाक्षरं कथा विघ्नोपशान्त्यर्थं वृणुयात् पञ्चवाडवान् जाप्यो नवान् मन्त्रेस्तैः पाठ्य सप्तशतीस्तवः प्रदक्षिण नमस्कारान् कृत्वा ते स्तुतिमाचरेत् कात्यायनी महामाये भवानी भुवनेश्वरी संसार सागरे मग्नम् मामुद्धर कृपामये ब्रह्म विष्णु शिवाराध्ये प्रसीद जगदम्बिके मनोभिलषितं देवी वरं देहि नमोऽस्तु ते इति सम्पार्थ शृणुयात् कथां नियतमानसः वक्तारं चापि सम्पूज्य व्यासबुद्ध्या यतात्मवान् माल्यालङ्कार वस्त्राद्यै सम्भूष्या प्रार्थयेच्च तं सर्वशास्त्रेतिहासज्ञ व्यासरूप नमोऽस्तु ते कथा चन्द्रोदयेनान्तः तमास्तोमं निराकुरु तदग्रे तु नवाहान्तं कर्तव्यनियमातदाह विप्रादीन उपवेश्यादौ सम्पूज्योपविशेत् स्वयं श्रोतव्यं सावधानेन चतुर्वर्गफलाप्तये गृहपुत्रकलत्प्राप्त धनचिन्तामपाश्य च सूर्योदयं समाराभ्य किञ्चित् सूर्ये वशीषिते मुहूर्तमात्रं विश्राम्य मध्याह्ने वाचयेत् सुधे मलमूत्रजया येषां लघुभोजनमिष्यते हविष्यानं वरं भोज्य सकृद्देव कथार्थिनाम् अथवा स्यात् फलाहारी पयो भुग्वा घृतासनः यथा स्यान्न कथा विघ्नः तथा कार्यं विचक्षणे कथा श्रवणनिष्ठानां वक्ष्यामि नियमं द्विजो ब्रह्म विष्णु महेशानां मध्ये ये भेददर्शिनः देवी भक्तिविहीनाये पाखण्डा हिंसका खलाः विप्रतुः नास्तिकायेन ते योग्या कथा श्रवे ब्रह्म स्वहरणे लुब्धाः परदारधनेषु च देव स्वहरणे तेषां नाधिकार कथा श्रवे ब्रह्मचारी च भूषायि सत्यवक्ता जितेन्द्रियः कथा समाप्तो भुञ्जीता पत्रावल्यां यतात्मवान् वृन्ता कञ्चकलिन्दीं च तेलं च द्विदलं मधु दग्धमन्नं परुषितं भावदुष्टं त्यजेद्व्रति आमिषं च मसूरान्नम् उदक्त्या दृष्टमेव च रसोनं मूलकं हिङ्गुं पलाण्डुं गृञ्जनं तथा कूष्माण्डं नलिकाशाकं न भुञ्जीत कथा प्रति कामं क्रोधं मदं लोभं दम्भं मानं च वर्धयेत् विप्रचुक्रपतिव्रत्याः पाककन्या पत्यञ्जतेः उदुक्यया वेदब्रह्मेण वदेद्या कथा प्रति वेदगो गुरुविप्राणां स्त्रीराज्ञा महतां तथा देवानां देवभक्तानां न निन्दां शृणुयादपि विनयं चार्दवं शौचं दयां चामितभाषणम् उदारं मानसं चैव कुर्यार्यस्तु कथा व्रते वित्रीकुष्ठेच्छये रुग्णो भाग्यहीनश्च पापकृत् दरिद्रश्चानपत्यश्च भक्तये मां शृणुयात् कथां वन्द्या वा काकवन्द्या वा
दुर्भगा वामृताभका पतद्गर्भाङ्गनायाचा ताभिः श्राव्या तथा कथा धर्मार्थ काम मोक्षश्च यो वाञ्छति विनाश्रमं भगवत्या भागवतं श्रोतव्यं तेन यत्नतः तथा दिनानि चैतानि नवयज्ञे समानिः तेषु दत्तं हुतं जप्तम् अनन्तं फलदं भवेत् एवं व्रतं नवाहं तु कृत्तोद्यापनमातरेत् महाष्टमे व्रतं यद्वत् तथा कायं फलेक्षुभिः निष्कामाश्रवणेनैव पूता भुक्तिं व्रजन्तिः भोगमोक्षप्रदानॄणां यतो भगवते परा पुस्तकस्य च वक्तुश्च पूजकाय तु नित्यशः वक्त्रा दत्तं प्रसादं तु विहीना भक्तिपूर्वकं कुमारी पूजये नित्यं भोजयेत् प्रार्थयेत् यः सुवासिनीश्च विप्राश्च तस्य सिद्धेन संशयः गायत्र्या नाम सहस्रं समाप्तावत् वा पठेत् विष्णो नाम सहस्रं च सर्वदोषोपशान्तये यस्या स्मृत्या जना मुक्त्या तपोयज्ञक्रियादिषु न्यूनं सम्पूर्णतां याति तस्माद् विष्णुं च कीर्तयेत् देव्या सप्तशती मन्त्रैः समाप्तो होममाचरेत् देवी माहात्म्यमूलेन नवानामनुनाथ वा गायत्र्या त्वमथा होमः पायसेन ससर्पिषा यतो भागवतं पेतद् गायत्रीमयमीरितं वाचकं तोषयेत् सम्यग् वस्त्रभूषाधनादिभिः प्रसन्ने वाचके सर्वाः प्रसन्ना तस्य देवताः ब्राह्मणान् भोजयेत् भक्त्या दक्षिणाभि च तोषयेत् पृथिव्यां देवरूपास्ते तुष्टे सुवीप्सितं फलं सुवासिनी कुमारीश्च देवी भक्त्या च भोजयेत् ताभ्योऽपि दक्षिणां दत्त्वा प्रार्थयेत् सिद्धिमात्मनः दद्या ददानि चान्यानि सुवर्णादापयस्विनी हयानि वान्मेदिनीं च तस्य सर्चयं फलं देवी भागवतं चेतद् लिखितं शोभनाक्षरं हेमसिंहासने स्थाप्य पट्टवस्त्रेण वेष्टितम् अष्टम्यां वा नवम्यां च वाचकायार्चिताय च दद्यासभोगान् भुक्त्वेह दुर्लभं मोक्षमाप्नुयात् दरिद्रो दुर्बलो बालः तरुणो जठरोऽपि वा पुराणवेत्ता वन्द्यः स्यात् पूज्यो मानश्च सर्वदा सन्ति लोकस्य बहवो गुरवो गुणजन्मता सर्वेषामपि तेषां च पुराणज्ञः परो गुरुः पौराणिको ब्रह्मणम् अस्तु व्यासासनसमाश्रितः पौराणिको ब्रह्मणस्तु व्यासासनसमाश्रितः आसमाप्ते प्रसङ्गे तु नमस्कुर्यान् कस्यचित् पौराणिकीं कथां दिव्यां येऽपि शृण्वन्त्य भक्तितः तेषां पुण्यफलं नास्ति दुःखदारिद्र्यभागिनाम् असम्पूज्य पुराणं तु ताम्बूलकुसुमादिभिः ये शृण्वन्ति कथां देव्याः ते दरिद्रा भवन्ति हि कीर्तमानां कथां त्यक्त्वा ये व्रजन्त्य नतो नराः भोगान्तरे प्रणश्यन्ते तेषां दारश्च सम्पदा ये च तुङ्गसनारूढा कथां शृण्वन्ति दाम्बिका ते वायसा भवन्त्यत्र भुक्त्वा निरययातनां ये चाढ्यासनसंस्थाता ये वीरासनसंस्थिताः शृण्वन्ति च कथां दिव्यां ते शूररुजुनसाखिनः कथायां कीर्त्यमानायां ये वदन्ति दुरुत्तरं रासभास्ते भवन्तिह कृकलासास्तता परं निन्दन्ति ये पुराणाज्ञान् कथां वा पापहारिणीं ते तु जन्मशतं दुष्टाः नकाशु न संशयः ये शृण्वन्ति कथां वक्तुः समानासनसंस्थिताः दुर्कल्पसमं पापं लभन्ते नरकालयाः ये च प्रणम्य शृण्वन्ति ते भवन्ति विशद्रुमा
सयाना ये पिशृण्वन्ति भवन्त्या जगराहया ये कदा तन पौराणीं न शृण्वन्ति कथां नराः ते घोरं नरकं भुक्त्वा भवन्ते मनसोपराः ये कथां नानुमोदन्ति विघ्नं कुर्वन्ति ये सखाः कोट्यब्धं निरयं भुक्त्वा भवन्ति कामसोपराः आसनं भाजनं द्रव्यं फलं वस्त्राणि कम्बलं पुराणज्ञाय यच्छन्ति ते व्रजन्ति हरिपदम् पुराणपुस्तकास्यापि ये पट्टावसनं नवं प्रयच्छन्ति शुभं सूत्रं ते नरा सुखभागिनः पुराणानां तु सर्वेषां श्रवणाद् यत् फलं लभेत् तस्मात् शतगुणं पुण्यं देवी भागवतात् लभेत् यथा सरित्सु प्रवर गंगा देवी सुशंकरः काव्ये रामायणं यत्वद् ज्योतिमस्तु यथा रवि अहलादकानां चन्द्रश्च धनानां च यथा यशः समावतां यथा भूमिः गाम्भीर्ये सागरो यथा मन्त्राणां चैव सावित्री पापनाशे हरिस्मृतिः अष्टादश पुराणानां देवी भागवतं तथा येन कैन्याप्युपायेन न कृत्वा शृणोति चेत् न सत्यं तत्फलं वक्तुं जीवन्मुक्ता स एव हि राजशत्रुभये प्राप्ते महामारि भये तथा दुर्विक्षे राष्ट्रभङ्गे च तत्शान्तये शृणुयादिदं भूतप्रेतविनाशाय राज्यलाभाय शत्रुतः पुत्रलाभाय शृणुयात् देवी भागवतं द्विजाः श्रीमद्भागवतं यस्तु पठेत्वा शृणुयादपि श्लोकार्धं श्लोकपादं वासायति परमां गतिं भगवत्या स्वयं देव्या श्लोकार्धेन प्रकाशितं शिष्या प्रशिष्यद्वारेण तदेव विपुलीकृतं न गायत्र्या परो धर्मो न गायत्र्या परं तपः न गायत्र्या समो देवो न गायत्र्या परो मनुः गातारं त्रायते यस्मात् गायत्री तेन शोच्यते सात्र भागवते देवी सरहस्या प्रतिष्ठिता अतो भागवतस्यास्य देव्या प्रीतिकरस्य च महान्त्यपि पुराणानि कलां नार्हन्ति षोडशीं श्रीमद्भागवतं पुराणममलं यद्ब्राह्मणानां धनं धर्मो धर्मसुतेन यत्र गदितो नारायणेनामनां गायत्र्याश्च रहस्यमत्र च मणिद्वीपश्च संवर्णितः श्रीदेव्या हिमभूभृते भगवते गीता च गीता स्वयं तस्मान्नास्य पुराणस्य लोकेऽन्यत्सन्दृशं परम् आकाशदेव संसेव्यं देवी भागवतं द्विजाः यस्याः प्रभावमखिलं न हि वेदधाता नो वा हरिन्न गेशो न हि चाप्यनन्तः हंसांसका अपि चते किमुतान्य देवाः तस्यै नमोऽस्तु सततं जगदम्बिकायै यत्पादवपङ्कजरजा समवाप्य विश्वं ब्रह्माश्रितनुदिनन्तु बिभर्ति विष्णुः रुद्रश्च संहरन्ति नेतरथा समर्थाः तस्यै नमोऽस्तु सततं जगदम्बिकायै सुधातुपारान्तात्रिदशतरुवाटे विलसिते मणिद्वीपे चिन्ता मणिमय गृहे चेत्रानुचिरे विराजन्ते इमं वां परशिव इति स्मेरवदनां नरो ध्यात्वा भोगं भजते खलु मोक्षं च लभते ब्रह्मेशाच्युतशक्त्राद्यै महर्षिभिरुपासिता जगतां श्रेयसेशास्तु मणिद्वीपाधिदेवता ॐ श्रीस्कन्दपुराणे मानसखण्डे श्रीमद्देवी भागवत माहात्म्ये देवी भागवती श्रवण विधि वर्णनम नाम पंचमोध्याय संपूर्ण।